Yeah. Yes. नमस्कारः। अद्य क्षम्यतां 15 निमेषाणां विलम्बः कक्षायां जातः, अतः अहं क्षमां याचे। पूर्वमेव सूचना प्रदत्ता आसीत्। अधुना विषयान् आरभामहे। यद्यपि अत्र अस्माभिः पृथ्वीलक्षणमारभ्य विचारः आरब्धः। तत्र शरीरं द्विविधं, योनिजम् अयोनिजं च। तत्र अयोनिजम् अनपेक्ष्य शुक्रशोणितं देवर्षीणां शरीरं धर्मविशेषसहितेभ्यः अणुभ्यः जायते। क्षुद्रजन्तूनां यातनाशरीराणि अधर्मविशेषसहितेभ्यः अणुभ्यो जायन्ते। शुक्रशोणितसन्निपातजं योनिजं तद्विधं जरायुजम् अण्डजं च। मानुषपशुमृगाणां जरायुजं पक्षिसरीसृपाणाम् अण्डजम्। अत्र यद्यपि इमे विषयाः अत्यन्तम् आपाततः सरलाः अस्माभिः ज्ञाताः एव दृश्यन्ते, परन्तु व्याख्यानेषु नैके विशेषाः अत्र प्रतिपादिताः विद्यन्ते। बहवः व्याख्यानं पठित्वा स्वयमेव प्रश्नान् अपि अत्र पृच्छन्ति। प्रथमम् आपाततः प्रतिपादितं विषयम् अवगच्छामः, तदनन्तरं कांश्चित् विशेषान् तत्र पश्यामः। तत्र विशेषतः शरीरविषये शरीरेन्द्रियविषयभेदात् इति यदुक्तं तदस्माभिः प्रथमम् अवगन्तव्यम्। शरीरेन्द्रियविषयभेदात् कोऽयं विशेषः? एवं पृथिव्याः कार्यपृथिव्याः विभजनकरणकाले किमर्थं शरीरेन्द्रियविषयभेदात् शरीरेन्द्रियविषयसंज्ञकं कार्यम् इति किमर्थं विभक्तम्? कोऽयं प्रपञ्चः? प्रपञ्चस्य अवगमनं यदा अपेक्षितं, कोऽयं प्रपञ्चः इति प्रश्नस्य मूलं तावत् मम अनेन सह कः सम्बन्धः इति विषयः। सर्वस्यापि जिज्ञासितुः पुरुषस्य जिज्ञासा विषयः कः? अनपेक्षितं किमर्थं जिज्ञासते? असंबद्धं किमर्थं जिज्ञासते? असंगतं किमर्थं जिज्ञासते? संगतं जिज्ञासते, संबद्धं जिज्ञासते, सप्रयोजनं जिज्ञासते, अपेक्षितं जिज्ञासते। एवञ्च यदि सप्रयोजनं तर्हि अपेक्षितं भवति, यदि च संबद्धं तर्हि संगतं भवति। जिज्ञासितुः पुरुषस्य जिज्ञासा विषयः सप्रयोजनकः स्यात् तर्हि अपेक्षितो भवति, संबद्धः स्यात् तर्हि सुसंगतो भवति। कः सम्बन्धः? का वा तत्र अपेक्षा इति विचारे मम अनेन प्रपञ्चेन सह कः सम्बन्धः इति विषयः स्थापनीयः। तत्र एकः सम्बन्धः अनुभवः। प्रपञ्चस्य अनुभवः मे जायते। कथं जायते? इन्द्रियद्वारा जायते। मम अनुभवः प्रपञ्चस्य इन्द्रियद्वारा शरीरावच्छेदेन जायते इति अस्माकम् अनुभवः। तर्हि अस्माभिः एवं चिन्तनीयम्, आत्मा तावत् अत्र अनुभवस्य अधिकरणम्। अनुभवम् अधिकरणभूतम् आत्मानं तावत् चिन्तयन्तु, एकत्र स्थापयन्तु। परन्तु अनुभूतिव्यवस्थायाम्, अनुभवव्यवस्थायां कति पदार्थाः सम्बद्धाः सन्ति इति विचारे क्रियमाणे समग्रः प्रपञ्चः अत्र सन्निहितो वर्तते।
समग्रः प्रपञ्च एव त्रिधा विभक्तुं शक्यते। एकं शरीरं यत् अनुभवस्य अवच्छेदकं, यदवच्छेदेन आत्मा अनुभवं प्राप्नोति तदवच्छेदकं भोगावच्छेदकं शरीरम् इत्युच्यते। एवञ्च यत्र यत्र आत्मा यस्मिन् यस्मिन् अवच्छेदके आत्मा अनुभूतिं प्राप्नोति तत्सर्वं शरीरशब्देन उच्यते। यद्यपि आत्मा सर्वव्याप्तः, यथा मम आत्मा न केवलम् अत्र मम शरीरे, अपि तु मम आत्मा तावत् मम शरीरेण अधिगृहीतेषु सर्वेषु वस्तुषु, सङ्गणकेऽपि मम आत्मा व्याप्नोति। एवं एतादृशानि यानि साधनानि सन्ति तेषु साधनेष्वपि आत्मा व्यापृतो वर्तते। एवञ्च आत्मनः व्याप्तिः सर्वत्र वर्तते इत्यतः आत्मा सर्वत्र अनुभवं न प्राप्नोति। यदि आत्मनि सर्वावयवाव अथवा सर्वांशावच्छेदेन आत्मनि यदि ज्ञानम् अनुभूतिः उत्पद्येत तर्हि आत्मनः अनुभूतिः न केवलम् एकस्मिन् शरीरे अपि तु सर्वेषु शरीरेषु स्यात्, परन्तु मम आत्मनः अनुभूतिः अनुभवः मम शरीरावच्छेदेनैव अनुभूयते। तत् अनुभूतस्य अनुभवसिद्ध्यं तेन अन्यत्र न भवति। तेन शरीरलक्षणम् अनेन सम्पन्नम् आत्मनः अनुभवावच्छेदक अनुभूति सम्पादनस्थानं यदस्ति तदेव शरीरम्। अतएव अन्य सर्वं शरीरं नास्ति। शरीरशरीरिणोः सम्बन्धः अनुभवावच्छेदकत्वेन भवति। अतएव मम शरीरम् एतत्, भवतां शरीरं भवतां शरीरं, सङ्गणकादिकम् अस्माकं शरीरं नास्ति। परन्तु अन्यान्य अणुपरिमाणाकारकैः शरीरैः अपि अन्यजीवाः बहवः अस्माकं शरीरे बहु कृमयः सन्ति। नानाकृमयः अपि स्वस्वानुभवं प्राप्नुवन्ति। बैक्टीरियास् इत्युच्यते खलु, बैक्टीरिया तदपि शरीरमेव। एवञ्च तथा तत्र आत्मनः अनुभूतिः जायते। एवञ्च एतत् सर्वं यत्र यत्र आत्मनः अनुभूतिः जायते तत्सर्वम् आत्मनः शरीरम्। अनुभूति बाह्यवस्तुनः अनुभव संपादनाय किञ्चित् साधनं द्वारम् अपेक्षते, तद् इन्द्रियम्। अन्यः सर्वं विषयः यद्यद् अनुभवगोचरं भवति तत्सर्वमपि विषयशब्देन उच्यते। एवञ्च एतद्विहाय प्रपञ्चे किमस्ति? आत्मा अनन्तरम् अनुभवः इति विषयं त्यजन्तु। अन्यः सर्वं विषये आगतम्। यद्यपि आत्मापि विषये आगतः, यथा आत्मा स्वस्वानुभवस्य विषयः, तस्मात् आत्मापि विषये आगतः। एवम् अनुभवोऽपि विषये सम्पादितः, यथा अनुभवोऽपि अनुभवस्य विषयः। एवञ्च समग्रः प्रपञ्चोऽपि शरीर इन्द्रिय विषयव्यवस्थया ग्रहीतुं शक्यते। अत एव समग्रं कार्यजातं शरीरेन्द्रिय विषयव्यवस्थया संगृहीतं शास्त्रकारैः। अन्यथा केवलम् एवं शरीरेन्द्रिय विषयः इति केवलं मनसि एवं विभागः आगतः, तदर्थं विभागः कृतः इति नास्ति। परन्तु समग्र प्रपञ्चस्य परिगणनं कथं करणीयमिति दृष्ट्या विचारे क्रियमाणे शरीरेन्द्रिय विषयसंज्ञकं कार्यमिदम् इति व्यवस्था शास्त्रकारेण दर्शिता। तत्र तत्शरीरं तावत् द्विविधं लोके दृश्यते, योनिजम् अयोनिजं च। किञ्चित् योनिजम् अर्थात् शुक्रशोणितसम्बन्धेन योनिविशेषे यत् जायते तत् शरीरं योनिजम् इत्युच्यते। यथा मानुषशरीरं योनिजम्, तत्र शुक्रशोणितसन्निपातेन अणुद्वयस्य संयोगेन एतादृशशरीरस्य उत्पत्तिर्जायते। अतएव योनिजं पुनः द्विविधं भवति। किञ्चित् साक्षात् मनुष्यादीनां जरायुजं भवति, केषाञ्चित् पशुपक्षीणाम् अण्डजं भवति। यथा सर्पाणाम् अण्डजं भवति, यथा सर्पाणां साक्षात् शरीरात् शरीरान्तरं बहिर्नायाति, अपि तु किञ्चित् अण्डं बहिर्निर्गच्छति,
पक्षिणः अपि अण्डं बहिर्निर्गच्छति, अण्डात् पुनः शरीरोत्पत्तिर्जायते। परन्तु अन्य जरायुजं नाम अन्यशरीराणां शरीरादेव शरीरोत्पत्तिर्जायते। एवञ्च शरीरात् शरीरोत्पत्तिर्वा अण्डजात् शरीरोत्पत्तिर्वा उभयथापि योनिजम् इत्युच्यते। परन्तु अयोनिजं किञ्चिदस्ति, यत्र योनिसम्बन्धो नास्ति, शुक्रशोणितादिव्यवस्थया शरीरं नास्ति, अपि तु तदनपेक्षैव तादृशसम्बन्धमनपेक्षैव साक्षात् सृष्टिर्जायते, सङ्कल्पमात्रा सृष्टिर्जायते। कदाचित् पुराणेषु श्रुतं स्यात् सङ्कल्पमात्रा सृष्टिः। अहं न जानामि सङ्कल्पमात्रा सृष्टिं त्यजन्तु। इदानीं यथा अस्माकं ब्याक्टीरिया सृष्टिर्भवति खलु, तद् योनिजसृष्टिर्नास्ति, अयोनिजसृष्टिः। यथा अस्माकं वैरस् इत्यादीनां सृष्टिर्जायते, एतत् सर्वम् अयोनिजसृष्टिः। यतः तत्र धर्मो वा अधर्मो वा, अतएव अधर्मः इत्युक्तम् उक्तं। क्षुद्रजन्तूनां यातनाशरीराणि अधर्मविशेषसहितेभ्यः अणुभ्यः जायन्ते। अणुभ्यः नाम एतत् ब्याक्टीरिया। अधर्मविशेषसहितेभ्यः, यतः अधर्मविशेषः, यतः तत्र अधर्मोऽपि योजितः अस्ति, तेनैव तेषां यातनामयत्वं भवति, अतः यातनाकारणत्वं भवति। एतत् क्षुद्रजन्तूनां। देवतानां तावत् धर्मविशेषेण, यतः ऋषीणां देवतानां तावत् यत् शरीरोत्पत्तिर्भवति तत् सङ्कल्पमात्रेण भवति, तत् योनिर्न भवति, धर्मविशेषसहितात् अणुभ्यः एव साक्षादेव। अतएव साक्षात् पदार्थेभ्यः शरीरसृष्ट्यादिकं क्रियते। अतएव योनिजम् अयोनिजं, योनिजमपि द्विविधम् अयोनिजमपि द्विविधम् इति क्रमेण शास्त्रकारेण अत्र वैविध्यं सम्पादितम्। अहं पुनः पठामि। शरीरं द्विविधं योनिजम् अयोनिजं च, तत्र अयोनिजम् अनपेक्ष शुक्रशोणितम् अनपेक्ष्य देवर्षीणां शरीरं, देवानां ऋषीणां च शरीरं धर्मविशेषसहितेभ्यः अणुभ्यः जायते। क्षुद्रजन्तूनां यथा अत्यन्तं कृमीणां बैक्टीरिया वैरस् इत्यादीनां यातनाशरीराणि अधर्मविशेषसहितेभ्यः अणुभ्यः जायन्ते, अयोनिजम् एतत्। शुक्रशोणितसन्निपातजं योनिजं, शुक्रशोणितसन्निपातेन जायमानं योनिजं, तद्विधं जरायुजम् अण्डजं च। जरायुजं नाम मनुष्य पशुमृगाणां जरायुजं, शरीरात् साक्षात् शरीरोत्पत्तिः च जरायुजम् इत्युच्यते। द्वितीयं तावत् अण्डजम्, अण्डात् जायते इति अण्डजम्। एवञ्च एवं द्विविधं शरीरं भवति इति अत्र शरीरभेदः दर्शितः। एवञ्च अत्र अभिसन्धिः विशेषः उच्यते। धर्मसहितः अधर्मसहितः इति कथं निर्णीयते? धर्मविशेषेण सहिताः अणवः कथं भवन्ति, अधर्मविशेषेण सहिताः कथं भवन्ति इति चेत्, शरीरारम्भे परमाणवैव कारणं, न शुक्रशोणितसन्निपातः। वस्तुतः परमाणुमारभ्य शरीरम् उत्पद्यते, परमाणुद्वारा परमाणुना शरीरारम्भो जायते। परन्तु परमाणु शरीरारम्भे तावत् कापि क्रिया अपेक्षिता। एवञ्च क्रिया यदि परमाणु क्रिया भवति, क्रियातः विभागः, विभागात् पूर्वदेशसंयोगनाशः, पूर्वदेश उत्तरदेशसंयोगः, उत्तरदेशसंयोगः सति द्वणुकोत्पत्तिः, द्वणुकोत्पत्त्यात् त्रिणुकोत्पत्तिः, त्रिणुकोत्पत्त्यात् चतुर्णुकोत्पत्तिः, एवं क्रमेण शरीरोत्पत्तिः अपेक्षिता। एवं क्रमेण शरीरोत्पत्तिकाले प्रथमक्रिया तावत् कथं जायते इति केनापि वक्तुं न शक्यते। प्रथमक्रिया तावत् यत्र धर्मसम्बन्धेन प्रथमक्रिया जायते, तदानीं तत्र विशिष्टशरीरोत्पत्तिर्जायते। अधर्मसम्बन्धेन क्रिया परमाणुः समानः एव, तत्तु अधर्मसम्बन्धेन यदा जायते तदानीं यातनामयशरीरं जायते इति क्रमेण तत्र क्रियोत्पत्तेः मूलरूपेण तत्र अदृष्टविशेषः स्वीकृतः। सः अदृष्टविशेषः कार्यानुमीयः, कार्यं दृष्ट्वा अनुमीयते, एष धर्मः अधर्मो वा धर्मो वा इति। एवञ्च शरीर उत्पत्तौ यथा शुक्रशोणितयोः सङ्गमः अस्माकं शरीरोत्पत्तौ दृष्टः, तथा अन्यत्र तावत्
तथा साक्षात् अदृष्टादिकं द्रष्टुं न शक्यते, परन्तु कार्येण अनुमीयानि भवन्ति तादृशानि तत्त्वानि। अतएव शास्त्रकारैः कार्यानुमितान् हेतून् स्वीकृत्य परमाणुभिः तान् संयोज्य अत्र कथं सृष्टिर्जायते इति सृष्टिक्रमः वर्णितः अस्ति। अत एव अत्र शास्त्रप्रमाणानि द्रष्टव्यानि, न तु साक्षात् शास्त्रकारेण एतत् सर्वं कथम् उक्तं सा किं दृष्टवान् वा इति चेत् कार्यानुमेयाः केचन प्रारम्भाः भवन्ति। एवञ्च यातनामयशरीरस्य मूलकारणं तावत् यद्यपि सप्रमाणुः, परन्तु सः अधर्मविषयसहितः भवति चेत् तदानीं तस्य यातनामयशरीरत्वे कारणत्वं सम्भवति इति तत्र शास्त्रकाराणाम् आशयः। तत्र वस्तुतः कथं सृष्टिर्जायते इत्यत्र नैकानि मतानि सन्ति, तद्विवरणम् अहं न गच्छामि। ते च न शरीरेन्द्रियगुणाः तस्मात् अहङ्कारेण एकवाक्यत्वाभावात् प्रदेशवृत्तिः। ते च इति के? तत्र पूर्वं त्रिविधं चास्याः कार्यं शरीरेन्द्रिय विषय भेदादित्युक्तं। तदनन्तरं तावत् शरीरव्यवस्था वर्णिता। शरीरव्यवस्था वर्णनात् परं प्रदेशवृत्ति वृत्तित्वात् अयावद्द्रव्यभावित्वात् बाह्येन्द्रिय अप्रत्यक्षत्वाच्च तथा अहं शब्देनापि पृथिव्यादि शब्दव्यतिरेकात्। तत्र अहमित्यनेन किमुच्यते? शरीरादिकं नोच्यते। अहमित्यनेन शरीरव्यतिरिक्तः कश्चन पदार्थः उच्यते। यतः अहमिति यद्यपि शरीरं कदाचित् दर्श्यते, इदम् अहम्, अहं शुक्लः, अहं नीलः इत्येवं रूपेण कदाचित् शरीराणि दर्श्यन्ते, परन्तु शरीरमेव अहं न भवति। शरीरातिरिक्तः कश्चित् अहं पदार्थः लोके अङ्गीकर्तव्यः इति शास्त्रकाराणाम् अभिप्रायः वर्तते। एवञ्च एते गुणाः मध्ये मध्ये कश्चित् त्रुटिरस्ति, अत एव एकनिमिषः। चिन्ता नास्ति सर्। व्याख्यानपुस्तके मध्ये किञ्चित् त्रुटिरस्ति। भागे गतम्। अस्तु, तदहम् अन्विष्य अनन्तरं कथयिष्यामि। एवञ्च अत्र विषयः एषः, पृथिव्याः वर्णनम् एतावत्पर्यन्तं कृतं, शरीरेन्द्रियविषयभेदपर्यन्तं पृथिव्याः वर्णनं कृतम्। अन्यः अपरः भागः किञ्चित् लुप्तो दृश्यते, अनन्तरम् अहं गृहीत्वा पश्यामि। एवञ्च इदानीम् एतावता प्रबन्धेन अस्माभिः पृथिवीलक्षणं यावत् पृथ्वीविभागपर्यन्तं प्रशस्तभाष्यस्य भागाः पठिताः। तत्र अन्यत्र च सूत्रेषु प्रथमाध्यायस्य
प्रथमाह्निकपर्यन्तमपि अस्माभिः सूत्राणि कारणसामान्ये द्रव्यकर्मणां कर्माकरणम् इत्युक्तं कर्माकरणमुक्तम् इति पर्यन्तं 31 सूत्राणि प्रथमाध्यायस्य प्रथमाह्निकपर्यन्तमपि अस्माभिः सूत्राणि पठितानि। समवायात् सामान्यकम् कश्चन मां बोधयितुं शक्नोति किमपि कुत्रापि मध्ये त्यक्तं वा सूत्राणि मया त्यक्तानि वा द्रव्याणां सर्वं पठितमेव दृश्यते मम अतः मया एतत् सर्वं भवद्भिः सह पठितं वा इति न स्मरामि अहं कोऽपि मां बोधयति वा किं जातमिति कियत्पर्यन्तं सूत्राणां क्रमः पठितः अस्माभिः उषा सर पश्यामि सर एकनिमेषं सर देवर्षीणां शरीरं यातनाशरणम् अत्र एकवचनोपयोगः अन्यत्र बहुवचनोपयोगः स्त्रीयोगः वा कर्तुं स्वातन्त्र्यमेव एवं वस्तुतः अत्र कुत्रापि मया एतत् न लक्षितं धवल महोदयेन पृष्टमस्ति देवर्षीणां शरीरम् इत्यत्र एकवचनप्रयोगः अस्ति अपरत्र तावत् क्षुद्रजन्तूनां यातना शरीराणि इति प्रयोगः अस्ति अत्र कोऽपि विशेषः अस्ति वा इति कर्तुः स्वातन्त्र्यं वा इति पृच्छति वस्तुतः कर्तुः स्वातन्त्र्यं स्यात् ऊहा तु कर्तुं शक्यते शास्त्रकाराणाम् ऊहा प्रयोजनभेदेन तैः प्रयोग एवं कृतः इति मम तावत् ऊहा भवति देवर्षीणां शरीरं नित्यं भवति देवर्षीणां शरीरं बहुकालनिष्ठं नित्यमित्युच्यते किमर्थम् इत्युक्ते ते तावत् अमराः भवन्ति खलु सृष्टिमारभ्य आप्रलयं यावत् शरीरम् एकमेव भवति तेषां तेनैव शरीरेण सर्वत्र सञ्चरन्ते परन्तु क्षुद्रजन्तूनां तथा न भवति प्रतिक्षणं तेषां शरीरनाशो भवति शरीराणि उत्पद्यन्ते क्षणे एव 10 शरीराणि स्वीकुर्वन्ति क्षुद्रजन्तवः एकं शरीरं त्यक्त्वा शरीरान्तरं प्रविशन्ति यथा just fraction of second तेषां लाइफ एवं तादृश यातनामय शरीराणि प्रतिक्षणं स्वीकुर्वन्ति इत्यतः तत्र बहुवचनप्रयोगः कृतः स्यात् देवर्षीणां शरीरं तावत् एकमेव तिष्ठति एकः देवः उत्पन्नश्चेत् सः आप्रलयं तावत् शरीरम् अमरत्वेन तस्य तिष्ठति इत्यतः एवं शरीरमिति अन्येषां क्षुद्रजन्तूनां शरीराणि इति बहुवचनप्रयोगः शास्त्रकारेण कृतः स्यादिति तु मम ऊहा एवं सप्रयोजनः तस्य शास्त्रकारस्य प्रयोगः इति तु स्वातन्त्र्यमपि भवितुमर्हति सर द्रव्यपदार्थ निरूपणं यावत् पठितं सर द्रव्यपदार्थ निरूपण प्रकरणं प्रचलति तत्र अग्रे वदामि सर नाम सूत्रप्रकरणे कियत् पठितं तत्र तावत् द्रव्यप्रकरणे तत्र तावदहं जानामि द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यं तथा गुणः संयोग विभाग वेदानां कर्म समानम् एतत् सर्वं पठितं वा इति अहं मम तु तावत् यथा पठितवान् इत्यतः अहं पठितमिति भाति भवन्तः पठितवन्तः इति न जानामि इत्यतः पृच्छामि अन्ये केऽपि तत्र सन्देशद्वारा वक्तुं शक्नुवन्ति Today's lecture available on Adhyaya 4 and Nika Sutra 5. I would like to know which you are following, which book you are following. Okay. नैव तत् यत्र आरब्धं मया तत्र अग्रे गतम् आसीत् तन्नास्ति पृथ्वीलक्षणमेव तत्र प्रशस्तपादभाष्ये मया अवलोकितं तदनन्तरभाष्यं न प्राप्तम् इत्यतः अहं पुनः पठित्वा भवद्भ्यः सूचयामि सूत्रभागे कियत्पर्यन्तम् अस्माभिः गतम् इति न स्मरामि अहम् अस्तु
अहम् इतः आरभामि. Sir, the previous video I am seeing, sir, that has the page number at 204, sir. Dravye Atma iti asti, sir, tatra. You are in page number 204 in the last lesson, 15th session. तत्तु प्रशस्तपादभाष्ये. Yes, sir. अन्यत्र सूत्रे सूत्रः सम्यक् नास्ति. तत् अग्रे गतं मया. तत् वृथा दृष्ट्वा अग्रे गतं मया. अस्तु, अहम् अत्रैव आरभामि. सूत्राणि प्रथमारभ्य एकवारं पुनः पठामि. तेन किं भवति, एकवारम् आवृत्तिरपि जायते सूत्राणां. तदपि उत्तमः पक्षः. पुनः अस्माभिः विचारः आरब्धुं शक्यते. अहं सूत्रपाठमेव पठामि पुनरेकवारम्. अद्य आवृत्तिर्भवतु. प्रथमतः आरभ्य सूत्रपाठः. प्रथमं सूत्रम् अत्र अथातो धर्मं व्याख्यास्यामः इति धर्मव्याख्यानपरकं प्रथमं सूत्रं. प्रतिज्ञापकं सूत्रं. प्रतिज्ञासूत्रम् अथातो धर्मं व्याख्यास्यामः इति वैशेषिकभाष्यस्य प्रथमसूत्रं. तदनन्तरं धर्मलक्षणपरकं. यतः अभ्युदय निःश्रेयस सिद्धिः स धर्मः इति धर्मव्याख्यानम् अत्र कृतम्. तदनन्तरं च तद्वचनाद् आम्नायस्य प्रामाण्यम् इति तृतीयं सूत्रं. तत् स्मृतेः प्रामाण्य परकं सूत्रं. तद्वचनाद् आम्नायस्य प्रामाण्यम्, धर्मवचनाद् आम्नायस्य प्रामाण्यम् इति. तदनन्तरं धर्मविशेषप्रसूतात् द्रव्यगुणकर्मसामान्यविशेषसमवायानां पदार्थानां साधर्मवैधर्माभ्यां तत्त्वज्ञानात् निःश्रेयसम् इति अन्ततो गत्वा मोक्षप्राप्तिः कथं भवति इति विचारः अत्र प्रतिपादितः. तदनन्तरं च पञ्चमं सूत्रं पृथिव्यापस्तेजो वायुराकाशं कालो दिगात्मा मनः इति द्रव्याणि इति द्रव्यनिरूपणपरकं पञ्चमं सूत्रम्. षष्ठं सूत्रं रूपरसगन्धस्पर्शाः संख्याः परिमाणानि पृथक्त्वं संयोगविभागौ परस्तापरत्वे बुद्धयः सुखदुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः इति गुणानां संख्यापकं सूत्रम्. तदनन्तरं च उत्क्षेपण अपक्षेपण आकुञ्चनं प्रसारणं गमनमिति कर्माणि. सदनित्यं द्रव्यवत् कार्यं कारणं सामान्यविषयवदिति द्रव्यगुणकर्मणाम् अविशेषः इति द्रव्यगुणकर्मणां साधर्म्यप्रकरणम् अष्टमसूत्रे निरूपितम्. अनन्तरं नवमे सूत्रे द्रव्यगुणयोः सजातीयारम्भकत्वं साधर्म्यम्. द्रव्यगुणयोः सजातीयारम्भकत्वं दृष्टं, तदपि अङ्गीकृतम्. तदनन्तरं च कर्म कर्मसाध्यं न विद्यते इति कर्म कर्मजन्यं न भवति इति दर्शितं. तदपि अस्माभिः व्याख्यातं. कर्म कर्मजन्यं न भवति, अपि तु कर्म कर्मान्तरं न जनयति, अपि तु वेगद्वारा कर्मजन्यम्. आद्यकर्म प्रति गुरुत्वादिकं कारणं, नोदनादिकं कारणं, द्वितीयकर्मादिकं प्रति प्रथमकर्म न कारणम्, अपि तु वेगः कारणम् इति शास्त्रकारेण सयुक्तिकं प्रतिपादितम्. तदनन्तरं न द्रव्यं कार्यं कारणं च वदति. कार्यं द्रव्यं स्वकार्यं वा स्वकारणं वा न हन्ति, न नाशयति इति एकं सूत्रं. तत् नियम एतादृश सूत्राणि नियमकारकाणि सूत्राणि, अर्थात् नियमपराणि सूत्राणि. These are basic rules तेन प्रतिपादितानि. कर्म कर्मणा न जायते, द्रव्यं सजातीय द्रव्यान्तरं जनयति, द्रव्यं कार्यं कारणं च न नाशयति, गुणाः उभयथा, गुणाः कार्यं कारणं च नाशयन्ति, एवं च स्वकार्यं स्वकारणं च गुणाः नाशयन्ति. कार्यविरोधि कर्म, कर्म किं भवति, कार्यविरोधि, अर्थात् कार्यात् स्वयं नश्यति. सफलं जायते चेत् कर्म नश्यति. क्रियागुणवत् समवायिकारणमिति द्रव्यलक्षणम्. पञ्चमदशं सूत्रं द्रव्यलक्षणं निरूपयति. क्रियागुणवत् समवायिकारणम् इति द्रव्यलक्षणमपि निरूपितम् अस्माभिः. तदनन्तरं च निरूपितं द्रव्याश्रयी अगुणवान् संयोगविभागेषु अकारणम् अनपेक्ष इति गुणलक्षणं निरूपितं. द्रव्याश्रयी
अगुणवान् गुणे गुणो नास्ति इति संयोगविभागेषु अकारणम् अनपेक्षः इति द्रव्यगुणलक्षणम्। तदनन्तरञ्च कर्मलक्षणम्। एकद्रव्यम् अगुणं संयोगविभागेषु अनपेक्षकारणमिति कर्मलक्षणम् इति षोडशम्। द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यम्। प्रायशः इत आरभ्य अस्माभिः व्याख्येयम्। द्रव्यगुणकर्मणां द्रव्यं कारणम् इति सामान्यम्। अर्थात द्रव्यस्य गुणस्य कर्मणाञ्च द्रव्यमेव समवायिकारणम् इति त्रयाणामपि द्रव्यसमवायिकारणकत्वम् इति यदस्ति तत् त्रयाणामपि साधर्म्यम् इति अस्य सूत्रस्य अभिप्रायः। द्रव्यगुणकर्मणां सामान्यम् अर्थात् साधर्म्यं द्रव्यं कारणं कारणम् इत्युक्ते समवायिकारणम् इत्यर्थः। एवञ्च द्रव्यकारणकत्वं द्रव्यसमवायिकारणक वृत्ति सजातिमत्वम् इति त्रयाणां साधर्म्यम् इति। द्रव्यं पृथक् निरूपितं, गुणः पृथक् निरूपितः, कर्म पृथक् निरूपितं, त्रयाणामपि साधर्म्यं पुनः एकवारं निरूपितं। तथा गुणः गुण असमवायिकारणकत्वं त्रयाणां धर्मः। अर्थात् एतेषां त्रयाणां द्रव्यगुणकर्मणां द्रव्यं यथा कारणं गुणोऽपि कारणं। गुणः कथं कारणम् इत्युक्ते द्रव्यं समवायिकारणत्वेन कारणं, गुणः असमवायिकारणत्वेन कारणम्। एवञ्च एतेन किमुक्तं द्रव्योत्पत्तौ अपि गुणः कारणं। यथा पटोत्पत्तौ तन्तुभ्यः पटोत्पत्तौ तन्तुसंयोगः कारणं। तन्तुसंयोगः गुणः असमवायिकारणं। यथा तन्तुः समवायिकारणं तन्तुसंयोगः असमवायिकारणं, संयोगः गुणः तत्तु असमवायिकारणं भवति द्रव्यस्य पटस्य द्रव्यस्य। एवमेव गुणस्य तन्तुरूपद्वारा पटरूपं जायते। पटे यद् रूपम् उत्पद्यते नीलरूपं, पटः नीलो जायते चेत् पटे यद् नीलरूपम् उत्पन्नं नीलरूपस्य असमवायिकारणं तन्तुगतरूपं। तन्तुगतं यद् नीलरूपं तत् पटगतं रूपं जनयति। एवञ्च अत्र असमवायिकारणं गुणः असमवायिकारणम् इति द्वितीयम् उदाहरणम्। एवं कर्मणामपि वेगः, द्वितीयादिकर्मणां वेगः कारणं, प्रथमकारणस्य गुरुत्वं कारणम्, अनन्तरं प्रथमपतनस्य प्रथमक्रियायाः गुरुत्वं कारणम् अथवा नोदनं कारणम् इत्येवं रीत्या क्वचित् संयोगः कारणं, क्वचित् विभागः कारणम्। एवञ्च एवं रीत्या कर्मणां संयोगः वा विभागो वा नोदनं वा अथवा गुरुत्वं वा द्रवत्वं वा इत्येवमादयः गुणाः कारणमित्यतः असमवायिकारणमित्यतः तथा गुणः अपि कारणं। द्रव्यगुणकर्मणां गुणः एव कारणं, गुणः असमवायिकारणम् इत्यर्थः। तत्र केचन प्रश्नाः पृष्टाः, ते प्रश्नाः अपि अत्र पठित्वा व्याख्यानं पठित्वा अस्माभिः उत्तराणि दत्तानि। तत्र कानिचित् उदाहरणान्यपि अत्र दृष्टानि सन्ति, तानि उदाहरणानि अपि दत्तानि। तदनन्तरं संयोगविभागवेगानां कर्म समानम्। संयोगविभागवेगः कस्यचित् एकस्य कर्मणः अनेककार्यकारित्वम् आह। एवञ्च कर्म कारणं भवति। कस्य कारणं भवति इत्युक्ते संयोगविभागवेगानां कारणं भवति। कर्म समानम्। एकं कर्म समानकालमेव नाना कार्याणि जनयति। तत् एवम् अन्येषां सामर्थ्यं नास्ति। एकं द्रव्यं द्रव्यदशकं जनयति इति नास्ति। एकं द्रव्यं द्रव्यान्तरं जनयति, परन्तु दशद्रव्याणि जनयति इति वक्तुं न शक्यते। परन्तु एकं कर्म नाना गुणान् जनयति। तत् कथम् इत्युक्ते एकमेव कर्म संयोगं जनयति, उत्तरदेशसंयोगं, पूर्वदेशविभागं जनयति द्रव्ये, अनन्तरं द्रव्ये वेगमपि जनयति द्वितीयकर्मकारणार्थं, द्वितीयकर्मोत्पत्त्यर्थम्। एवञ्च एकस्मिन्नेव द्रव्ये उत्पन्नं कर्म समकालमेव तस्मिन् द्रव्ये संयोगं विभागं वेगं च जनयति इति कृत्वा संयोगविभागवेगानां कर्म समानं कारणं भवति इति एवम् उदाहरणं दर्शितम्। न द्रव्याणां कर्म कारणम्।
एवञ्च क्रियावता द्रव्येण आरंभक संयोगे जनिते तेन द्रव्यान्तरम् आरब्धं साक्षात् कर्मणा द्रव्यं न जायते इत्यर्थः। बहवः चिन्तयन्ति घटः कथम् उत्पन्नः, घटः कुलालकर्मणा घटः उत्पन्नः इति चिन्तयन्ति, परन्तु कुलालकर्मणा घटः उत्पन्नः, चक्रादीनां कर्मणा घटः उत्पन्नः, एवञ्च क्रियाद्वारा द्रव्यम् उत्पद्यते इति चिन्तयन्ति, परन्तु क्रियाद्वारा द्रव्योत्पत्तिर्नास्ति, अपि तु क्रियावतः द्रव्यस्य कारणेन तत्र गुणादिद्वारा एव द्रव्योत्पत्तिर्जायते, न तु साक्षात् क्रिया द्रव्योत्पत्तिः इति अयं विशेषः अत्र सूत्रे उक्तः। यद् द्रष्टव्यं, यद् वैशेषिकाणां विशेषः अन्यत्र नाङ्गीक्रियते। अतएव पश्यन्तु कथम् उत्पद्यते, द्रव्याणां साक्षात् कर्म कारणमेव न भवति, अपि तु कर्मजन्यः कश्चन गुणः, यथा परमाणु क्रिया जायते, क्रियातः परमाणुद्वयस्य संयोगो जायते, क्रियातः परमाणुद्वयस्य संयोगो जायते, संयोगतः द्वणुकस्य न तु परमाणुद्वय क्रियाकारणतः द्वणुकस्य उत्पत्तिर्नास्ति, अपि तु परमाणुद्वय क्रियया परमाणुद्वये यदा संयोगः जातः जनितः तादृश संयोगकारणतः द्रव्योत्पत्तिः, न तु क्रियया साक्षात् द्रव्योत्पत्तिः। एवमेव यदा चक्रं भ्रमति, चक्रभ्रमिकारणेन क्रियाकारणेन साक्षात् घटोत्पत्तिः न भवति, अपि तु कपालद्वयस्य संयोगः तत्र जायते, चक्रभ्रमेण कपालद्वयस्य संयोगः जायते, संयोगेन घटोत्पत्तिर्जायते। एवञ्च तत् क्रियातः संयोगः वा जायते, विभागो वा जायते, अथवा वेगो वा जायते। यदा संयोगः जनितः संयोगद्वारा द्रव्यान्तर उत्पत्तिरङ्गीक्रियते, न तु साक्षात् क्रिया द्रव्योत्पत्तिः नाङ्गीक्रियते इति अयं विशेषः अस्माकं अनेन सूत्रेण ज्ञाप्यते। कुत एवं स्वीकृतं, कुत एवम् आग्रहः भवतां साक्षात् क्रिया द्रव्योत्पत्तिः किमर्थं नाङ्गीक्रियते, व्यतिरेकात्। कुत एवम् इत्यतः व्यतिरेकात्, निवृत्तेः उत्तरसंयोगेन कर्मणि निवृत्तेः द्रव्योत्पद्यते इति न कर्मणः द्रव्यकारणत्वं विनश्यदवस्थं च कर्म न द्रव्यकारणं। तत्र निवृत्तेः इति व्यतिरेकात् नाम तस्य नाशात्। कर्म कियत्पर्यन्तं तिष्ठति, क्षणद्वयावस्थायी भवति। एकस्मिन् क्षणे कर्म उत्पत्तिर्जायते, द्वितीये क्षणे कर्म तिष्ठति, कर्मणः अवस्थाकाले दशाकाले उत्तरदे पूर्वदेश संयोग स्वाश्रये पूर्वदेश संयोगं नाशयति, विभागं जनयति, उत्तरदेश संयोगं च कारयति। एतावत् फलोत्पत्ति कालेनैव कर्मणः नाशात् द्रव्योत्पत्तिपर्यन्तं कर्म न तिष्ठति। यदा पश्यन्तु, उदाहरणं कथयामि। परमाणु क्रिया जाता, क्रियातः तत्र पूर्वदेश संयोगः नष्टः, उत्तर विभागः जातः, उत्तरदेश संयोगो जातः, तत् अन्येन परमाणुना सह संयोगः जातः। यदा च संयोगः जातः तस्मिन् क्षणे क्रिया नष्टा। किमर्थं? क्रियायाः दुक्षणावस्थायित्वात् क्रिया नष्टा। यदि क्रिया नष्टा, तथा ऊर्ध्वं संयोगोत्पत्तेः अनन्तरं द्रव्य तत्र जणुकम् उत्पद्यते। जणुकोत्पत्तिपर्यन्तं क्रियायाः अवस्थितिः नास्ति इत्यतः नाशात् क्रियातः द्रव्यम् उत्पद्यते इति वक्तुं न शक्यते इति। एतत् तार्किकव्यवस्थया क्रियायाः द्रव्यकारणत्वम् अङ्गीकर्तुं न शक्यते इति वैशेषिकाणाम् आशयः। एवञ्च एतद् अयं विशेषः, एतद् विशेषः अस्माभिः द्रष्टव्यः। अन्यशास्त्रेभ्यः अयं विशेषः वर्तते। एवं द्रव्याणां द्रव्यं कार्यं समानम्। बहूनाम् एकस्य आरम्भकत्वम् उक्त्वा इदानीम् एकस्मिन् कार्ये बहूनाम् आरम्भकत्वम् उच्यते। सत्यं पूर्वम् एतावत्पर्यन्तं बहूनां कार्याणां कृते एकं कारणं कथं भवति इति दर्शितं। यथा द्रव्यं कारणं, द्रव्यगुणकर्मणां द्रव्यं कारणं, द्रव्यगुणकर्मणां गुणः कारणं, कर्म कस्यापि न कारणम्, अपि तु संयोगविभागवेगानां कर्म कारणम्, अन्येषां कर्म कारणं न भवति। इदानीं
एकं कार्यं एकं परन्तु बहूनि कारणानि इति उदाहरणं दर्श्यते। द्रव्याणां द्रव्यं कार्यं सामान्यम्। एवञ्च द्रव्याणि नाना भवन्ति, तेभ्यः एकं द्रव्यं जायते। यथा उदाहरणं तन्तवः नाना भवन्ति, नानातन्तुभ्यः एकः पटो जायते। एवञ्च आरब्धं द्रव्यम् एकम्, आरम्भकानि द्रव्याणि नाना। एवञ्च नानारम्भकैः द्रव्यैः एकं द्रव्यम् आरभ्यते इत्यतः एकं द्रव्यं एवञ्च कार्यम् एकं, कारणानि नाना इति उदाहरणं दर्शितम्। द्रव्याणां द्रव्यं कार्यं सामान्यम्। एवञ्च द्रव्यकार्यत्वम्, एकद्रव्यकार्यत्वं द्रव्याणां सामान्यलक्षणं, सामान्यधर्मः इति उक्तम्। नानाद्रव्याणां सामान्यधर्मः इत्यर्थः। गुणवैधर्म्यात् न कर्मणां कर्म। ननु यथा द्रव्याणां द्रव्यं कार्यं, गुणानां गुणः कार्यं, तथा कर्मणामपि कर्म कार्यं स्यात्। नानाद्रव्यैः यथा एकं द्रव्यम् आरभ्यते, गुणैः गुणः यथा आरभ्यते, यथा परमाणुभ्यः परिमाणात् परिमाणम् आरभ्यते, रूपात् रूपम् आरभ्यते, तथा कर्मणामपि कर्म किमर्थं नारभ्यते इति चेत् न गुणवैधर्म्यात्। द्रव्यगुणयोः सजातीयारम्भकत्वं दृष्टं, परन्तु कर्म कर्मसाध्यं न विद्यते इति सूत्रेण कर्मजनकत्वं कर्मस्य प्रतिषिद्धम्। अतः कर्मणाम् एवं रूपेण कर्मणामपि व्यवस्था भूयात् इति वक्तुं न शक्यते। परन्तु अत्र कोऽपि हेतुर्नोक्तः, केवलं पूर्वोक्तः अर्थः स्मरितः। गुणवैधर्म्यात् अर्थात् गुणवैधर्म्यात् इत्युक्ते गुणानाम् अपेक्षया वैधर्म्यात्। गुणानां तावत् तत्र बहुकालस्थायित्वं वर्तते। गुणाः संयोगादयः बहुकालं तावत् तिष्ठन्ति, तस्मात् तेषां द्रव्योत्पादकत्वं वक्तुं शक्यते। गुणोत्पादकत्वं यथा तन्तौ यद्रूपं तत्तु बहुकालं तिष्ठति, अतः पटरूपं जनयति। परन्तु एवं रूपेण गुणानां द्रव्याणां यथा बहुकालस्थितिरस्ति, तथा कर्मणां बहुकालस्थितिर्नास्ति। एकमेव कर्म बहुकालं न तिष्ठति इत्यतः गुणापेक्षया वैधर्म्यात्, अर्थात् तत्र अवस्थितेः अभावात् कर्म कर्मणां कारणं भवति इति वक्तुं न शक्यते इत्यर्थः। अतएव गुणम् उत्पाद्य कर्म विरमते इत्येव यत् सूत्रं पूर्वमुक्तं तदेव अत्र अनूदितं, पुनः सम्पादितम्। इतः आरभ्य संख्याविषयं पुनः अग्रिमकक्षायां पश्यामः। संख्याविषयम् अग्रिमकक्षायां पश्यामः। इदानीं कोऽपि अत्र प्रश्नः चेत् पश्यामि। अनन्तरं प्रश्नान्तरं यद्यपि नैके प्रश्नाः प्रेषिताः सन्ति, तान् प्रश्नानपि अहं, यतः ते प्रश्नाः अग्रिम पाठविषयसम्बद्धाः सन्ति इत्यतः तस्मिन् काले एव तान् प्रश्नान् स्पृशामि इत्युक्त्वा अद्यन्तकक्षां समापयामः। कोऽपि प्रश्नः चेत् पृच्छताम्, अन्यथा कक्षा समाप्ता। अस्ति वा कोऽपि प्रश्नः? अत्र तु लिखितः नास्ति सर. Nobody wrote here or nobody raised hand, so if sir personally if anything is sent you can send. परन्तु अन्य अनेके प्रश्नाः ईमेल् द्वारा प्रेषिताः सन्ति, तान् प्रश्नान् पाठनकाले स्वीकरिष्यामि। तथैव सर. यस् सर. ओके, नमस्ते, धन्यवादाः।